നമസ്തേ പ്രിയ പ്രേക്ഷകാः ശ്രോതാരശ്ച सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः डॉक्टर मारार्जी। चीना राष्ट्र उत्पन्नानाम् उपरि अमेरिका सर्वकारेण कृतं 10% करस्य प्रतिक्रियाकरम् आयोजयितुं चीना राष्ट्रेणापि आरम्भः कृतः। अमेरिका अङ्गारकानाम् असंस्कृत तैलानां बृहत् प्रदर्शनयानानां कार्षिकोपकरणानां च उपरि 15% करः व्यवस्थापयितुं चीना राष्ट्रमपि निश्चिकाय। अमेरिका राष्ट्रस्य एकपक्षीयं करवर्धमानं लोकवाणिज्यसङ्घटनायाः नियमान् उल्लङ्घयति। एतद्वारा राष्ट्रयोः मध्ये वित्तव्यापारसहकरणे अनिश्चितत्वं स्पर्धा च सञ्जाता इति चीना राष्ट्र अधिकारिणः प्रस्तावयन्ति। धन्यवादः।